ओम अस्मद्गुरुभ्यो नमः। हरियष्टकम् हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः। सगंगा सगया सेतुः सकाशी स च पुष्करम् जिह्वाग्रे वर्तते यस्य हरिरित्यक्षरद्वयम्। वाराणस्यां कुरुक्षेत्रे नैमिषारण्य एव च यत्कृतं तेन येनोक्तं हरिरित्यक्षरद्वयम्। पृथिव्यां यानि तीर्थानि पुण्याण्यायतनानि च तानि सर्वाण्यशेषानि हरिरित्यक्षरद्वयम्। गवां कोटिसहस्राणि हेमकन्यासहस्रकं दत्तं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम्। ऋग्वेदो अथ यजुर्वेदः सामवेदोऽप्यथर्वणः अधीतस्तेन येनोक्तं हरिरित्यक्षरद्वयम्। अश्वमेधैर्महायज्ञैः नरमेधैस्तथैव च इष्टं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम्। प्राणप्रयाणपाथेयं संसारव्याधिनाशनं दुःखात्यन्तपरित्राणं हरिरित्यक्षरद्वयम्। बद्धः परिकरस्तेन मोक्षाय गमनं प्रति सकृदुच्चारितं येन हरिरित्यक्षरद्वयम्। फलश्रुति हरियष्टकमिदं पुण्यं प्रातरुत्थाय पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिश्रियावहं। प्रह्लादेन कृतं स्तोत्रं दुःखसागरशोषणं यः पठेत् स नरो याति तद्विष्णोः परमं पदम्।